अथ रामः प्रसन्नात्मा श्रुत्वा वायुसुतस्यः प्रत्यभाषत दुर्धर्षः श्रुतवान्नात्मनि स्थितम्। अथ रामः प्रसन्नात्मा श्रुत्वा वायुसुतस्यः प्रत्यभाषत दुर्धर्षः श्रुतवान्नात्मनि स्थितम्। ममापि तु विवक्षास्ति काचित् प्रतिविभीषणम् श्रुतमिच्छामि तत्सर्वं भवद्भिः श्रेयसि स्थितैः। मित्रभावेन सम्प्राप्तं न त्यजेयं कथञ्चन दोषो यद्यपि तस्य स्यात् सता मे तदगर्हितम्। सुग्रीवस्त्वथ सद्वाक्यम् आभाष्य च विमृश्य च ततः शुभतरं वाक्यम् उवाच हरिपुङ्गवः। सुदुष्टोऽप्याप्य दुष्टो वा किमेष रजनीचरः ईदृशं व्यसनं प्राप्तं भ्रातरं यः परित्यजेत्। को नाम स भवेत्तस्य यमेष न परित्यजेत्। वानराधिपतेर्वाक्यं श्रुत्वा सर्वानुदीक्ष्य च ईषदुस्मयमानस्तु लक्ष्मणं पुण्यलक्षणम् इति होवाच काकुत्सो वाक्यं सत्यपराक्रमः। अनधीत्य च शास्त्राणि वृद्धाननुपसेव्य च न शक्यमीदृशं वक्तुं यदुवाच हरीश्वरः। अस्ति सूक्ष्मतरं किञ्चित् यदत्र प्रतिभाति मे प्रत्यक्षं लौकिकं वापि विद्यते सर्वराजसु। अमित्रास्तत्कुलीनाच्च प्रातिदेश्याच्च कीर्तितोः व्यसनेषु प्रहर्तारः तस्माद्वयमिहागतः। अपापास्तत्कुलीनाच्च मानयन्ति स्वकान् हितान् एष प्रायो नरेन्द्राणां शङ्कनीयस्तु शोभनः। यस्तु दोषत्वया प्रोक्तो आदानेरिबलस्य च तत्र ते कीर्तयिष्यामि यथा शास्त्रमिदं शृणु। न वयं तत्कुलीनाश्च राज्यकाङ्क्षी च राक्षसः पण्डिता हि भविष्यन्ति तस्मात् ग्राह्यो विभीषणः। अव्यग्राश्च प्रहृष्टाश्च न भविष्यन्ति सङ्गताः प्रणादश्च महानेषां ततोऽस्य भयमागतम्। इति भेदं गमिष्यन्ते तस्मात् ग्राह्यो विभीषणः। न सर्वे भ्रातरस्ताता भवन्ति भरतोपमाः मद्विधा वा पितुः पुत्राः सुहृदो वा भवद्विधाः। एवमुक्तस्तु रामेण सुग्रीवः सह लक्ष्मणः। उत्थायेदं महाप्राज्ञः प्रणतो वाक्यमब्रवीत् रावणेन प्रणिहितं तमवेगी विभीषणम्। तस्याहं निग्रहं मन्ये क्षमं क्षमवतां वरा राक्षसो जिह्वया बुद्ध्या सन्दिष्टोऽयमिहागतः। प्रहर्तं त्वयि विश्वस्ते प्रच्छन्नो मयि वानघ लक्ष्मणे वा महाबाहो सवध्यश्च वै सह। रावणस्य नृशंसस्य भ्राता केशविभीषणः एवमुक्त्वा रघुश्रेष्ठं सुग्रीवो वाहिनीपतिः। वाक्यज्ञो वाक्यकुशलं ततो मौनमुपागमत्। सुग्रीवस्य तु तद्वाक्यं श्रुत्वा रामो विमृश्य च
ततः शुभतरं वाक्यम् उवाच हरिपुङ्गवम् सुदुष्टोऽप्याप्य दुष्टो वा किमेष जनीचरः सूक्ष्ममप्यहितं कर्तुं ममाशक्तः कथञ्चन पिशाचान् दानवान् यक्षान् पृथिव्यां चैव राक्षसान् अङ्गुल्यग्रेण तान् हन्याम् इच्छन् हरिगणेश्वरा श्रूयते हि कपोतेन शत्रुः शरणमागतः अर्चितश्च यथा न्यायं स्वैश्च मांसैर्निमन्त्रितः सहितं प्रतिजग्राह भार्याहर्तारमागतम् कपोतो वानरेष्ट्रेष्ट किं पुनर्मद्विधो जनः ऋषेः कण्वस्य पुत्रेण कण्डुना परमर्षिणो शृणुगाथां पुरागीतां धर्मिष्ठां सत्यवादिनां बद्धाञ्जलिपुटं दीनं याचन्तं शरणागतं न हन्यादानृशंस्यार्थमपि शत्रुं परन्तपा आर्तो वा यदि वा दृप्तः परेषां शरणागतः अपि प्राणान् परित्यज्य रक्षितव्यः कृतात्मनां तच्छेद्भयाद्वा मोहाद्वा कामाद्वापि न रक्षति स्वया शक्त्या यथा न्यायं तत्पापं लोकगर्हितं विनष्टः पश्यतो यस्या रक्षितो शरणागतः आदाय सुकृतं तस्य सर्वं गच्छेदरक्षितः एषं दोषो महानत्र प्रपन्नानां रक्षणे अस्वर्ग्यं चायशस्यं च बलवीर्यविनाशनं करिष्यामि यथार्थं कण्डोर्वचनमुत्तमम् धर्मिष्ठं च यशस्यं च स्वर्गं स्यात्तु फलोदये सकृदेव प्रपन्नाय तवास्मीति च याचते अभयं सर्वभूतेभ्यो ददाम्येतद्व्रतं मम आदयैनं हरिश्रेष्ठ दत्तमस्याभयं मया विभीषणो वा सुग्रीवा यदि वा रावणः स्वयं रामस्य तु वचः श्रुत्वा सुग्रीवः प्लवगेश्वरः प्रत्यभाषत काकुत्स्थं सौहार्देनाभिचोदितः किमत्र चित्रं धर्मज्ञ लोकनाथः सुखावहः यत्त्वमार्यं प्रभाषेथाः सत्त्ववान् सत्पथे स्थितः मम चाप्यन्तरात्मायं शुद्धं वेत्ति विभीषणम् अनुमानाच्च भावाच्च सर्वतः सुपरीक्षितः तस्मात् क्षिप्रं सहस्माभिस्तुल्यो भवतु राघवां विभीषणो महाप्राज्ञः सखित्वं चाभ्युपैतुरहां ततस्तु सुग्रीववचो निशम्यत दरीश्वरेणाभिहितं नरेश्वरः विभीषणेनाशु जगाम संगमं पतत्रिराजेन यथा पुरन्दरः ततस्तु सुग्रीववचो निशम्यत दरीश्वरेणाभिहितं नरेश्वरः विभीषणेनाशु जगाम संगमं पतत्रिराजेन यथा पुरन्दरः इति भेदं गमिष्यन्ते तस्माद्ग्राह्यो विभीषणः न सर्वे भ्रातरस्तात भवन्ति भरतोपमाः मद्विधा वा पितुः पुत्राः सुहृदो वा भविदाः
एवमुक्तस्तु रामेण सुग्रीवः सह लक्ष्मणः उत्थायेदं महाप्राज्ञः प्रणतो वाक्यमब्रवीत् रावणेन प्रणिहितं तमवेहि विभीषणं तस्याहं निग्रहं मन्ये क्षमं क्षमवतां वरां राक्षसो जिह्वया बुद्ध्या सन्दिष्टोऽयमिहागतः प्रहर्तं त्वयि विश्वस्ते प्रच्छन्नो मयि वा नघ लक्ष्मणे वा महाबाहो सबध्यत्स च वै सह रावणस्य नृशंस्यस्य भ्राता केशविभीषणः एवमुक्त्वा रघुश्रेष्ठं सुग्रीवो वाक्यज्ञो वाक्यकुशलं ततो मौनमुपागमत् सुग्रीवस्य तु तद्वाक्यं श्रुत्वा रामो विमृश्य च ततः शुभतरं वाक्यम् उवाच हरिपुङ्गवं सुदुष्टो वाप्यदुष्टो वा किमेष रजनीचरः सूक्ष्ममप्यहितं कर्तुं ममाशक्तः कथञ्चन पिशाचान् दानवान् यक्षान् पृथिव्यां चैव राक्षसान् अङ्गुल्यग्रेण तान् हन्यामि इच्छन् हरिगणेश्वरां श्रूयते हि कपोतेन शत्रुः शरणमागतः अर्चितश्च यथा न्यायं स्वैंसैर्निमन्त्रितः सहितं प्रतिजग्राह भार्याहर्तारमागतं कपोतो वानरश्रेष्ठ किं पुनर्मद्विदो जनः ऋषेः कण्वस्य पुत्रेण कणा परमर्षिणो शृणुगाथां पुरागीतां धर्मिष्ठां सत्यवादिनां बद्धाञ्जलिपुटं दीनं याचन्तं शरणागतं न हन्यादानुशंस्यार्थम् अपि शत्रुं परन्तपाम् आर्तो वा यदि वा दृप्तः परेषां शरणागतः अपि प्राणान् परित्यज्य रक्षितव्यः कृतात्मनां तञ्छेद्भयाद्वा मोहाद्वा कामाद्वापि न रक्षति स्वया शक्त्या यथा न्यायं तत्पापं लोकगर्हितं विनष्टः पश्यतो यस्या रक्षितुः शरणागतः आदाय सुकृतं तस्य सर्वं गच्छेदरक्षितः एवं दोषो महानत्र प्रपन्नानां रक्षणे अस्वर्ग्यं चायशस्यं च बलबीर्यविनाशनं करिष्यामि यथा तं तु कण्डोर्वचनमुत्तमं धर्मिष्ठं च यशस्यं च स्वर्ग्यं स्यात्तु फलोदये सकृदेव प्रपन्नाय तवास्मीति च याचते अभयं सर्वभूतेभ्यो ददाम्येतद्व्रतं मम आनयैनं हरिश्रेष्ठ दत्तमस्याभयं मया विभीषणो वा सुग्रीवा यदि वा रावणः रामस्य तु वचः श्रुत्वा सुग्रीवः प्लवगेश्वरः प्रत्यभाषत काकुत्स्थं सौहार्देनाभिचोदितः किमत्र चित्रं धर्मज्ञां लोकनाथसुकावकां यत्त्वमार्यं प्रभाषेताहं सत्त्ववान् सत्पथे स्थितः मम चाप्यन्तरात्मायं शुद्धं वेत्ति विभीषणम् अनुमानाच्च भावाच्च
सर्वतः सुपरीक्षितः तस्मात् क्षिप्रं सहास्माभिः तुल्यो भवतु राघवाम् विभीषणो महाप्राज्ञः सखित्वञ्चाभ्युपैतुनः ततस्तु सुग्रीववचो निशम्यत धरेश्वरेण विहितं नरेश्वरः विभीषणेनाशु जगाम संगमं पतत्रिराजेन यथा पुरन्दरः ततस्तु सुग्रीववचो निशम्यत विहितं नरेश्वरः विभीषणेनाशु जगाम संगमं पतत्रिराजेन यथा पुरन्दरः।